प्रसाद दे पाहि माम शंकर माम प्रसाद दे पाहि माम शंकर Thank you.
ओम जवम वस्त्राणि देवसा वसाथे शिवोरक्षद्रामन्तमोह सर्गाः अवातिरगमकदान विश्वाः हृदयद भद्रावरुणा सदेथे शिवराजादियदृणानन्दाभ्याङ्गमः वस्त्रार्थम् अक्षतान् समर्पदामि यद्योपवीतम् परमम् पवित्रम् प्रजापतेर्यत्सहजम् पुरस्तात् आदिश्यमध्यम् गणिबन्धु शुभ्रम् यज्ञोपवीतम् मलमस्तुदेवः शिवराजादियदृणानन्दाभ्याङ्गमः उपवीतार्थम् अक्षतान् समर्पदामि वस्त्रोपवीतानन्तरम् आचमनीयमाचमनीयम् समर्पयामि हिरण्यपात्रं मधो पूर्णं ददाति मधव्योऽसादीति एकधा ब्रह्मण उपहरति एकथैव यजमानादिस्तेजो दधाति श्रीमलाचार्यजगदरविन्दाभ्यां नमः आभरणार्थम् अक्षरान् समर्पयामि गन्धद्वारान्तराधर्षान् ृष्ये केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः इष्टवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अथोक्षगाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीमदाचार्यजगदरविन्दाभ्यां नमः नामपूजां समर्पयामि वनस्पतिरसोत्पन्नोऽगन्धाढ्यस्तमनोहरः आख्येस्सर्वदेवानां धूपोदं प्रणिधिरां साक्षं द्रवृद्धनियुक्तं बन्धनायोजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यदुरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने राहिमान्तर्गाध्वराधिभ्यो दण्डमोऽस्त्रे श्रीपराचार्यकरणानन्दाभ्यां नमः धूपमाघ्रापदामि दीपं दर्शयामि धूपदीपानन्तरम् आचमनीयमाचमनीयं समर्पयामि ॐ सोमोवा एकस्य राज्यमादत्ते यो राजा सङ्राज्यो दासो मे न जजते एव सुवामेतानि हवीनुंषि भवन्ति एतावन्तो वै देवानाकं सवाः प्र एवास्मै सवान् प्रयच्छन्ति स एनं पुनस्त्ववन्ते राज्ञा एव सो राजा भवति श्रीमदाचार्यकरणानविन्दाभ्यां नमः वेदोक्तकर्पूरमङ्गलकीरानन्दं दर्शयामि तस्य जपनस्य महेश्वरः श्रीपदाचार्यकरणानविन्दाभ्यां नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समराद श्रीपदाचार्यकरणानविन्दातराकं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारते गुरुर्ब्रह्मा गुरुर्विष्णुः
गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः। श्रीमदाचार्यचरणानन्दाभ्यां नमः। मनोरथान् प्रार्थयामि।